त्वं हि ब्रह्मैव साक्षात् परमुरुमहिमन् अक्षराणाम् अकारः तारो मन्त्रेषु राज्ञामनुरसि मुनिषु त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयः नागानामस्यनन्तः सुरसरिदपि च स्रोतसां विश्वमूर्ते ब्रह्मण्यानां बलिस्त्वं क्रतुषु च सभयज्ञोऽसि वीरेषु पार्थः भक्तानामुद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं नास्त्यन्तस्त्वद्विभूतेः विगसदतिशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रदानं यदिह भवदृते तन्न किञ्चित् प्रपञ्चे धर्मं वर्णाश्रमाणां श्रुतिपदविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति शनकैः सन्त्यजन्तो लभन्ते सत्तास्फूर्ति प्रियत्वात्मकमखिल पदार्थेषु भिन्नेष्वभिन्नं निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धं ज्ञानं कर्मापि भक्तिस्त्रिदयमिह भवत्प्रापकं तत्र तावद् निर्विण्णानामशेषे विषय इह भवेत् ज्ञानयोगेऽधिकारः सक्तानां कर्मयोगः त्वयि हि विनिहितो ये तु नाद्यन्तसक्ताः नाप्यत्यन्तं विरक्ताः त्वयि च धृतरसाः भक्तियोगो ह्यमीषां ज्ञानं त्वद्भक्ततां वा लघुसुकृतवशात् मर्त्यलोके लभन्ते तस्मात् तत्रैव जन्म बृहयति भगवन् नाकगो नारको वा आविष्टं मां तु दैवाद् भवजलनिधिबोधायिते मध्यदेहे त्वं कृत्वा कर्णधारं गुरुम् अनुगुणवातायितस्तारयेताः अव्यक्तं मार्गयन्तः श्रुतिभिरभिनयैः केवलज्ञानलुप्ताः क्लिश्यन्तेतीव सिद्धिं बहुधरजनुषाम् अन्त एवाप्नुवन्ति दूरस्थः कर्मयोगोऽपि च परमफले नन्वयं भक्तियोगः त्वामूलादेव हृत्यः त्वरितमयि भवत्प्रापको वर्धतां मे ज्ञानायैवादियत्नं मुनिरभवदते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमधियस्तस्य मुक्तिकराग्रे त्वद्ध्यानेऽपीह तुल्या पुनरसुकरता चित्तचाञ्चल्यहेतोः अभ्यास्यातासु शक्यं तदभिवशयितुं त्वत्कृपाचारुदाभ्यां निर्विण्णः कर्ममार्गे खलु विषमतमे त्वत्कदादौ च गाढं जातश्रद्धोऽपि कामानयि भुवनपते नैव शक्नोमि हातुं तद्भूयो निश्चयेन त्वयि निहितमनाः दोषबुद्ध्या भजंस्तान् पुष्णीयां भक्तिमेव त्वयि हृदयगते मंक्षुणङ्क्ष्यन्ति संगाः कश्चित् क्लेशाजिदात्तक्षयविमलमतिर्नुद्यमानो जनौघैः प्रागेवं प्राहविप्रो न खलु मम जनः कालकर्मग्रहाव चेतो मे दुःखहेतुः ददिह गुणगणं भावयत् सर्वकारीत्युक्त्वा शान्तो गतस्त्वां मम च कुरु विभो दादृशीं चित्तशान्तिम् ऐलप्रागुर्वशीं प्रत्यदिव्यशमनाः सेवमानश्चिरं तां
गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन् त्वद्भक्तिं प्राप्य पूर्णः सुखतरमचरत् तत्त्वदुद्धूय सङ्गं भक्तोत्तं संक्रिया मां पवनपुरपते हन्त मे रुन्धिरोगान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।